विद्या। अभी विद्या। 1 मिनट, ये सब रिकॉर्ड करना है क्या? 1 मिनट। Krishna Prabhuji, we are just trying. Oh, for experimental Yes. purpose. Okay. Yes, yes, Because, experimental purpose. okay. Thank you. No problem. Vidya, Vinaya, Sampanne, Brahmane, Gavi, Hastini, Shuni cha, Yeva, Shvapake cha, Panditaha, Samadarshinaha, Vidya Vinaya Sampanne, Brahmane Gavihastini, Shuni chaiva Shvapake cha, Pandita Samadarshinaha, Vidya Vinaya Sampanne Brahmane Gavihastini, Shuni chaiva Shvapake cha, Pandita Samadarshinaha. Vidya Vinaya Sampanne Brahmane Gavihastini, Shuni chaiva Shvapake cha, Pandita Samadarshinaha. विद्या विनय संपन्ने ब्राह्मणे गविहस्तनि शुनि चैव स्वपाके च पंडिता समदर्शिनः. Translation: The humble sages, by virtue of true knowledge, see with equal vision a learned and gentle Brahmana, a cow, an elephant, a dog, and dog eater, that is outcast person. Vidya Vinaya Sampanne, Vidya Vinaya Sampanne, Vidya Vinaya Sampanne, Vinaya Sampanne, Brahmane Gavihastini, Brahmane Gavihastini, Shuni chaiva Shvapake cha, Shuni chaiva Swapake cha, Shuni chaiva Shvapake cha, Pandita Samadarshinaha, Pandita Samadarshinaha, Vidya Vinaya Sampanne Brahmane Gavihastini, Vidya Vinaya Sampanne Brahmane Gavihastini, Vidya Vinaya Sampanne Brahmane Gavihastini, विद्या विनय संपन्ने ब्राह्मणे गविहस्तनि, Shuni chaiva Shvapake cha, Pandita Samadarshinaha, सुनि चैव स्वपाके च पंडिता समदर्शिनः, Shuni chaiva Shvapake cha, Pandita Samadarshinaha, सुनि चैव स्वपाके च पंडिता समदर्शिनः,
विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिता समदर्शिनः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि चैव स्वपाके च पंडितः समदर्शिनः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिता समदर्शिनः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि चैव स्वपाके च पंडितः समदर्शिनः वर्स नंबर 5.19 इह एव तैः जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः इहैव तैर्जित सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः इहैव तैर्जित सर्गः येषां साम्ये स्थितं मनः इहैव तैर्जितः सर्गः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः इहैव तैर्जित सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः इहैव तैर्जितः सर्गः निर्दोषं हि समं ब्रह्मणि ते स्थिताः Those whose minds are established in sameness and equanimity have already conquered the conditions of birth and death. They are flawless like Brahman, and they are already situated in Brahman. Ihaiva tairjita sargaha इहैव तैर्जितं इहैव तैर्जित सर्गः इहैव तैर्जितं येषां साम्ये स्थितं मनः येषां साम्ये स्थितं मनः
येषां मे मनः निर्दोषं हि समं ब्रह्म निर्दोषं हि ब्रह्म निर्दोषं हि समं ब्रह्म निर्दोषं निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः तस्माद् ब्रह्मणि ते तस्माद् तस्माद् ब्रह्मणि ते स्थिताः तस्माद् ब्रह्मणि ते स्थिताः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः इहैव इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः इहैव तैर्जितः येषां मे निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः इहैव तैर्जितः साम्ये मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि श्लोका नंबर 5.20 न प्रहृष्येत् प्रियं प्राप्य न उद्विजेत् प्राप्य च अप्रियम् स्थिरबुद्धिः सम्मूढः ब्रह्मवित् ब्रह्मणि स्थितः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियम् स्थिरबुद्धिर् असम्मूढः ब्रह्मवित् ब्रह्मणि स्थितः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियम्
प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य च प्रियम् स्थिरबुद्धिर असम्मूढ़ः ब्रह्मविद् ब्रह्मणि स्थितः। असम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियम्। स्थिरबुद्धिर असम्मूढ़ः ब्रह्मविद् ब्रह्मणि स्थितः। न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य ब्रह्मणि स्थितः। A person who neither rejoices upon achieving something pleasant nor laments upon obtaining something unpleasant, who is self-intelligent, who is unbewildered, and who knows the signs of God, is already situated in transcendence. न प्रहृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियम् नो द्विजेत् प्राप्य चाप्रियम् नो द्विजेत् प्राप्य चाप्रियम् नो द्विजेत् प्राप्य चाप्रियम् स्थिरबुद्धिर् असम्मूढः स्थिरबुद्धिरसम्मूढः बुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। ब्रह्मविद् ब्रह्मणि स्थितः। न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियम् न प्रहृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियम् न प्रहृष्येत् प्रियं प्राप्य प्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। न प्रहृष्येत् प्रियं प्राप्य द्विजेत् प्राप्य चाप्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः।
न प्रहीष्ये प्रियं प्राप्य प्राप्य च प्रियं बुद्धिरसम्मूढः मूढः ब्रह्मणि स्थितः Verse number 5.21. Bahya sparsheshu स्पर्शेषु asakta atma अशक्तात्मा vindati विन्द्यति atmani आत्मनि yat sukham यत् सुखं saha सः brahma yoga ब्रह्मयोग yukta atma युक्त आत्मा sukham सुखं akshayam अक्षयम् ashnute. अश्नुते बाह्य स्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् आत्मनि यत् सुखम् स ब्रह्मयोगयुक्तात्मा ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् अश्नुते. सुखम् अश्नुते बाह्य स्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् आत्मा यत् सुखम् स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् अश्नुते. युक्तात्मा सुखम् अक्षयम् अश्नुते बाह्य स्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् अश्नुते. आत्मनि यत् सुखम् च ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् अश्नुते. Such a liberated person is not attracted to material sense pleasure, but is always in trance, enjoying the pleasure within. In this way, the self-realized person enjoys unlimited happiness, for he concentrates on the Supreme. बाह्यस्पर्शेष्वसक्तात्मा बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् विन्दत्यात्मनि यत्सुखम्. Just for knowledge sake, I am telling those who find difficulty in joining the letters in the first line, you have to say Bahyasparsheshu asakta atma, like that it will be their first part. Second part, Vindati atmani yat sukham, like that you have to break and say those who cannot join properly. Now we will continue. Sabrahma yoga yuktatma Sabrahma yoga yuktatma Sukhamakshayam ashnute
सुखमक्षयम् अश्नुते सुखमक्षयमश्नुते बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयम् अश्नुते स ब्रह्मयोगयुक्तात्मा सुखमक्षयम् अश्नुते बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयम् अश्नुते बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयम् अश्नुते Verse number 5.22. ये हि संस्पर्शजाः भोगाः दुःख योनयः एवते आदि अंतवन्तः कौन्तेय न तेषु रमते बुधः ये हि संस्पर्शजा भोगाः दुःखयोनय एवते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः ये हि संस्पर्शजा भोगाः दुःखयोनय एवते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः ये हि संस्पर्शजा भोगाः दुःखयोनय एवते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः ये हि संस्पर्शजा भोगाः दुःखयोनय एवते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः
ये हि संस्पर्शजा भोगाः अद्यन्तवन्तः तेषु रमते बुधः An intelligent person does not take part in the sources of misery, which are due to the contact with the material senses. O son of Kunti, such places have a beginning and an end. So the wise men do not delight in them. ये हि संस्पर्शजा भोगाः ये हि संस्पर्शजा भोगाः ये हि संस्पर्शजा भोगाः ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते दुःखयोनय एव ते दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय आद्यन्तवन्त कौन्तेय तेषु रमते बुधः तेषु रमते बुधः ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते ये हि संस्पर्शजा भोगाः योनय ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते ये संस्पर्शजा भोगाः योनय एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः ये हि संस्पर्शजा भोगाः ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः ये हि संस्पर्शजा भोगाः योनय Verse number 23. Shaknoti इह एव यः सोढुं शरीर विमोक्षणात् काम क्रोध उद्भवम् वेगम सह युक्तः सह सुखी नरः
सहासु नरः शक्नोति हैव यः सोढुम् शक्नोति हैव यः सोढुम् प्राक् शरीर विमोक्षणात् शरीरोऽपि कामक्रोधोद्भवं वेगम् कामक्रोधोद्भवं वेगं स युक्त स सुखी नरः शक्नोति हैव यः सोढुम् प्राक् शरीर विमोक्षणात् कामक्रोधोद्भवं वेगं स युक्त स सुखी नरः शक्नोति हैव यः सोढुम् शरीर विमोक्षणात् कामक्रोधोद्भवं वेगं सुखी नरः. Before giving up this present body, if one is able to tolerate the urges of the material senses and check the force of desire and anger, he is well situated and happy in this world. Shaknoti haiva yas sodum. शक्नोति हैव यः Shaknoti haiva yas sodum. शक्नोति हैव यः प्राक्शरीर विमोक्षणात् प्राक्शरीर विमोक्षणात् कामक्रोधोद्भवं वेगम् कामक्रोधोद्भवं वेगम् स युक्त स सुखी नरः स युक्त स सुखी नरः शक्नोति हैव यः सोढुं प्राक् शरीर विमोक्षणात् शक्नोति हैव यः शक्नोति हैव यः सोढुं प्राक् शरीर विमोक्षणात् कामक्रोधोद्भवं वेगं स युक्त स सुखी नरः कामक्रोधोद्भवं वेगं कामक्रोधोद्भवं वेगं स युक्त स सुखी नरः शक्नोति हैव यः सोढुं प्राक् शरीर विमोक्षणात् कामक्रोधोद्भवं शक्नोति हैव यः सोढुं प्राक् शरीर विमोक्षणात् कामक्रोधोद्भवं वेगं स युक्त स सुखी नरः शक्नोति हैव यः सोढुम् प्राक् शरीर विमोक्षणात्
आज सीखा हुआ श्लोक वर्ष नंबर 5.18 to 5.23 मेरे से रिवीजन होगा, अब सिर्फ सुनना। विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिता समदर्शिनः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् अश्नुते। ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुम् प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्त स सुखी नरः। रिपीट आफ्टर मी। हरे कृष्णा कृष्णा हरे कृष्ण हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्ण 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 हरे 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 राम हरे हरे राम राम हरे राम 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 हरे हरे राम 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 हरे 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 हरे